जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः स वेन नाम तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितवनावनं गतोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः पौरात्यैः उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्राच्चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमतिदातदोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः। विख्यातपृथिरुतितापसोपदिष्टैः सूदात्यैः परिणुतभाविभूरिवीर्यः वेणार्त्या कबलितसम्पदं धरित्रीम् आक्रान्ता निजधनुषा समामकार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु अण्णादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमधूदुहस्त्वम् आत्मानं यजदिमगैस्त्वयि दृधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमक एत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ वृन्दाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षदा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विगिदपदः कदाभिदेव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐशिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तद्दादृग्भृतुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।